नमो वानरेशं नमो दिव्यभासं नमो वज्रदेहं नमो ब्रह्मतेजम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। श्री वेङ्कटाचलाधीशं श्रियाध्यासितवक्षसं श्रितचेतनमन्दारं श्रीनिवासमहं भजे। अथ सङ्कल्पः। श्रीमतु आदिवराह क्षेत्रे विराजमानस्य अखिलाण्डकोटि ब्रह्माण्डनायकस्य श्री पद्मावती जाने भगवतः श्री वेङ्कटेश्वर स्वामिनः सन्निधौ धर्म विग्रहस्य श्री रामचंद्र प्रभो पादसेवकस्य हनुमतः प्रसादेन अस्मिन् भुवने विशूचिका क्रिमिजनित समस्त दुष्प्रभाव निर्मूलन द्वारा सर्वेषां आस्तिक महाजनानां सर्वविध सुस्थिरता सिद्ध्यर्थं विद्या वित्त व्यापार देश रक्षणादि रंगेषु सर्वतोमुख अभिवृद्धि द्वारा श्री रामराज्यस्य पुनः व्यवस्थापनार्थं सद्भावानां सत्संकल्पानां सत्कार्याणां च सर्वतोमुख विजय सिद्ध्यर्थं भारतवर्षस्य अभिवृद्धौ निमग्नानां अधिकारिणां सैनिकानां कर्षकवणिगादीनां उपाध्याय वैज्ञानिक वैद्यादीनां च सर्वेषां सकुटुम्बानां आयुरारोग्य ऐश्वर्य सद्बुद्धीत्यादि सर्वशुभफल प्राप्त्यर्थं श्री रामचंद्र रूपांतरस्य श्रीमतु वेंकटेश्वर परब्रह्मणः श्रीमतु आंजनेयस्य च परिपूर्ण अनुग्रह सिद्ध्यर्थं श्रीमतु वाल्मीकि रामायण अंतर्गते सुंदरकांडे यथाशक्ति त्रयोदश सर्ग श्लोकपारायणं श्री धन्वन्तरि मंत्रपारायणं तथा श्री आंजनेय मंगलाष्टक पारायणं च अन्योन्य साहाय्येन। आचार्यमुखेन करिष्यामहे। श्रीराम प्रार्थना रामाय रामभद्राय रामचंद्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। श्री आंजनेय प्रार्थना गोष्पदीकृत वारासिं मशकीकृत राक्षसं रामायण महामाला रत्नं वंदे अनिलात्मजं श्री वाल्मीकि प्रार्थना पूजन्तं राम रामेति मधुरं मधुराक्षरं आरुह्य कविता शाखा वंदे वाल्मीकि कोकिलं श्री हनुमते नमः। अथ सुंदरकांडे त्रयोदश सर्गः। सगत्वा मनसा पूर्वं अशोकवनिकां शुभां उत्तरं चिन्तयामास वानरः मारुतात्मजः। सगत्वा मनसा पूर्वं अशोकवनिकां शुभां उत्तरं चिन्तयामास वानरः मारुतात्मजः। ध्रुवन्तु रक्षो बहुला भविष्यति वनाकुला अशोकवनिका अचिन्त्या सर्वसंस्कार संस्कृता। ध्रुवन्तु रक्षो बहुला भविष्यति वनाकुला अशोकवनिका अचिन्त्या सर्वसंस्कार संस्कृता। रक्षिणश्चात्र विहिताः नूनं रक्षन्ति पादपान् भगवानपि सर्वात्मा नातिक्षोभं प्रवाति वै तोयं संक्षिप्तोऽयं मयात्मा च रामार्थे रावणस्य च सिद्धिं मे संविधास्यन्ति देवाः सर्षिगणास्त्विह संक्षिप्तोऽयं मयात्मा च रामार्थे रावणस्य च सिद्धिं मे संविधास्यन्ति देवाः सर्षिगणास्त्विह। ब्रह्मा स्वयंभूः भगवान् देवाश्चैव दिशन्तु मे सिद्धिं अग्निश्च वायुश्च पुरुहूतश्च वज्रभृतु। ब्रह्मा स्वयंभूः भगवान् देवाश्चैव दिशन्तु मे सिद्धिं। सिद्धिम् अग्निश्च अग्निश्च वायुश्च वायुश्च पुरुहूतश्च पुरुहूतश्च वज्रभृतु वज्रभृतु वरुणः वरुणः पाशहस्तश्च पाशहस्तस्य सोमादित्यौ सोमादित्यौ तथैव च अश्विनौ च महात्मानौ मरुतः शर्व एव च वरुणः पाशहस्तश्च सोमादित्यौ तथैव च अश्विनौ च महात्मानौ मरुतः शर्व एव च सिद्धिं सर्वाणि भूतानि भूतानाञ्चैव यः प्रभुः दास्यन्ति मम ये चान्ये अदृष्टाः पथि गोचराः सिद्धिं सर्वाणि भूतानि भूतानाञ्चैव यः प्रभुः दास्यन्ति मम ये चान्ये अदृष्टाः पथि गोचराः तदुन्न सम्पाण्डुर पाण्डुर दन्तमव्रणम् दन्तमव्रणम् शुचिस्मितम् शुचिस्मितम् पद्मपलाशलोचनम् पद्मपलाशलोचनम् द्रक्ष्ये तदार्या रक्ष्येतदार्या वदनं कदान्वहम् प्रसन्नताराधिप प्रसन्नताराधिप तुल्यदर्शनम् तुल्यदर्शनम् तदुन्न सम्पाण्डुर तदुन्न सम्पाण्डुर दन्तमव्रणम् शुचिस्मितम् पद्मपलाशलोचनम् पद्मपलाशलोचनम् द्रक्ष्ये तदार्या रक्ष्येतदार्या वदनं कदान्वहम् वदनं कदान्वहम् प्रसन्नताराधिप प्रसन्नताराधिप तुल्यदर्शनम् तुल्यदर्शनम् क्षुद्रेण पापेन क्षुद्रेण पापेन नृशंस कर्मणा नृशंसकर्मणा सुदारुणालङ्कृत सुदारुणालङ्कृत वेषधारिणा वेषधारिणा बलाभिभूता हि बलाभिभूता हि अबला तपस्विनी अबला तपस्विनी कथं नु मे कथं नु मे दृष्टिपथेद्य दृष्टिपथेद्य सा भवेत् सा भवेत् क्षुद्रेण पापेन क्षुद्रेण पापेन नृशंस कर्मणा नृशंसकर्मणा सुदारुणालङ्कृत सुदारुणालङ्कृत वेषधारिणा वेषधारिणा बलाभिभूता हि बलाभिभूता हि अबला तपस्विनी अबला तपस्विनी कथं नु मे कथं नु मे दृष्टिपथेद्य दृष्टिपथेद्य सा भवेत् भवेत् सगत्वा सगत्वा मनसा पूर्वम् मनसा पूर्वम् अशोकवनिकाम् अशोकवनिका शुभाम् शुभाम् उत्तरम् उत्तरम् चिन्तयामास चिन्तयामास वानरः वानरः मारुतात्मजः मारुतात्मजः ध्रुवन्तु ध्रुवन्तु रक्षो बहुला रक्षो बहुला भविष्यति भविष्यति वनाकुला वनाकुला अशोकवनिका अशोकवनिका अचिन्त्या अचिन्त्य सर्वसंस्कार सर्वसंस्कार संस्कृता संस्कृता दक्षिणश्चात्र रक्षणश्चात्र विहिताः विहिताः नूनं रक्षन्ति नूनं रक्षन्ति पादपान् पादपान् भगवानपि भगवानपि सर्वात्मा सर्वात्मा। नातिक्षोभं नातिक्षोभं प्रवाति वै प्रवाति वै संक्षिप्तोऽयं संक्षिप्तोऽयं मयात्मा च रामार्थे रावणस्य च सिद्धिं मे संविधास्यन्ति देवाः सर्षिगणास्त्विह ब्रह्मा स्वयंभूः भगवान् देवाश्चैव दिशन्तु मे सिद्धिं अग्निश्च वायुश्च पुरुहूतश्च वज्रभृतु वरुणः पाशहस्तश्च सोमादित्यौ तथैव च अश्विनौ च महात्मानौ मरुतः सर्व एव च सिद्धिं सर्वाणि भूतानि भूतानां चैव यः प्रभुः दास्यन्ति मम ये चान्ये अदृष्टाः पथिगोचराः तदुन्न सम्पाण्डुर दन्तमव्रणं शुचिस्मितं पद्मपलाशलोचनं रक्ष्ये तदार्या वदनं कदान्वहं प्रसन्नताराधिप तुल्यदर्शनं शूद्रेण पापेन नृशंस कर्मणा सुदारुणालङ्कृत वेषधारिणा बलाभिभूता हि अबला तपस्विनी कथन्नु मे दृष्टिपथेद्य सा भवेत् इति सुन्दरकाण्डे त्रयोदश सर्गः श्रीरामस्तुतिः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। फलश्रुतिः बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगिता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। श्री हनुमते नमः। अथ धन्वन्तरि ध्यानम्। अच्युतानन्त गोविन्द विष्णो नारायणामृत रोगान् मे नाशयाशेषान् आशु धन्वन्तरे हरे आरोग्यं दीर्घमायुष्यं बलं तेजोधियं श्रियं स्वभक्तेभ्यः अनुगृह्णन्तं वन्दे धन्वन्तरिं हरिं धन्वन्तरेरिमं श्लोकं भक्त्या नित्यं पठन्ति ये अनारोग्यं न तेषां स्यात् सुखं जीवन्ति ते चिरं। ॐ नमो भगवते वासुदेवाय नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय वज्रजलौकहस्ताय। वज्रजलौकहस्ताय। सर्वामय विनाशनाय। सर्वामय विनाशनाय। त्रैलोक्यनाथाय। त्रैलोक्यनाथाय। महाविष्णवे स्वाहा। महाविष्णवे स्वाहा। ॐ वासुदेवाय विद्महे। वासुदेवाय विद्महे। सुधाहस्ताय धीमहि। सुधाहस्ताय धीमहि। तन्नो धन्वन्तरिः। तन्नो धन्वन्तरिः। प्रचोदयातु। प्रचोदयात्। अथ श्री आञ्जनेय। श्री आञ्जनेय। मङ्गलाष्टकम्। मङ्गलाष्टकम्। वैशाखे मासि। वैशाखे मासि। कृष्णायां। कृष्णायां। दशम्यां। दशम्यां। मन्दवासरे। मन्दवासरे। पूर्वाभाद्र। पूर्वाभाद्र। प्रभूताय। प्रभूताय। मङ्गलम्। मङ्गलम्। श्री हनुमते। श्री हनुमते। करुणारसपूर्णाय। करुणारसपूर्णाय। फलापूपप्रियाय च। फलापूपप्रियाय च। माणिक्यहारकण्ठाय। माणिक्यहारकण्ठाय। मङ्गलं श्री हनुमते। मङ्गलं श्री हनुमते। सुवर्चलाकळत्राय। सुवर्चलाकळत्राय। चतुर्भुजधराय च। चतुर्भुजधराय च। उष्ट्रारूढाय वीराय। उष्ट्रारूढाय वीराय। मङ्गलं श्री हनुमते। मङ्गलं श्री हनुमते। दिव्यमङ्गलदेहाय। दिव्यमङ्गलदेहाय। पीताम्बरधराय च। पीताम्बरधराय च। तप्तकाञ्चनवर्णाय। तप्तकाञ्चनवर्णाय। मङ्गलं श्री हनुमते। मङ्गलं श्री हनुमते। भक्तरक्षणशीलाय। भक्तरक्षणशीलाय। जानकी शोकहारिणे। जानकी शोकहारिणे। ज्वलत्पावकनेत्राय। ज्वलत्पावकनेत्राय। मङ्गलं श्री हनुमते। मङ्गलं श्री हनुमते। पम्पातीरविहाराय। पम्पातीरविहाराय। सौमित्रिप्राणदायिने। सौमित्रिप्राणदायिने। सृष्टिकारणभूताय। सृष्टिकारणभूताय। मङ्गलं श्री हनुमते। मङ्गलं श्री हनुमते। रम्भावनविहाराय। रम्भावनविहाराय। गन्धमादनवासिने। गन्धमादनवासिने। सर्वलोकैकनाथाय। सर्वलोकैकनाथाय। मङ्गलं श्री हनुमते। मङ्गलं श्री हनुमते। पञ्चाननाय भीमाय। पञ्चाननाय भीमाय। कालनेमिहराय च। कालनेमिहराय च। कौण्डिन्यगोत्रजाताय। कौण्डिन्यगोत्रजाताय। मङ्गलं श्री हनुमते। मङ्गलं श्री हनुमते। केसरीपुत्र दिव्याय। केसरीपुत्र दिव्याय। सीतान्वेषपराय च। सीतान्वेषपराय च। वानराणां वरिष्ठाय। वानराणां वरिष्ठाय। मङ्गलं श्री हनुमते। मङ्गलं श्री हनुमते। इति श्री आञ्जनेय। श्री आञ्जनेय। मङ्गलाष्टकम्। मङ्गलाष्टकम्। अथ नवग्रह प्रार्थना। नवग्रह प्रार्थना। आरोग्यं पद्मबन्धुः। आरोग्यं पद्मबन्धुः। वितरतु नितरां। वितरतु नितरां। सम्पदं सीतरश्मिः। सम्पदं सीतरश्मिः। भूलाभं भूमिपुत्रः। भूलाभं भूमिपुत्रः। सकलगुणयुतां। सकलगुणयुतां। वाग्विभूतिं च सौम्यः। वाग्विभूतिं च सौम्यः। सौभाग्यं देवमन्त्री। सौभाग्यं देवमन्त्री। रिपुभयशमनं। रिपुभयशमनं। भार्गवशौर्यमार्किः। भार्गवशौर्यमार्किः। दीर्घायुः सैंहिकेयः। दीर्घायुः सैंहिकेयः। विपुलतरयशः। विपुलतरयशः। केतुराचन्द्रतारम्। केतुराचन्द्रतारम्। अरिष्टानि प्रणश्यन्तु। अरिष्टानि प्रणश्यन्तु। दुरितानि भयानि च। दुरितानि भयानि च। शान्तिरस्तु। शान्तिरस्तु शुभं मेस्तु। शान्तिरस्तु शुभं मेस्तु। ग्रहाः कुर्वन्तु मङ्गलम्। ग्रहाः कुर्वन्तु मङ्गलम्। अथ क्षमा प्रार्थना। क्षमा प्रार्थना। यदक्षरपदभ्रष्टं यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देवा। तत्सर्वं क्षम्यतां देव। नारायण नमोऽस्तु ते। नारायण नमोऽस्तु ते। अथ भगवत्समर्पणम्। भगवत्समर्पणम्। कायेन वाचा मनसेन्द्रियैर्वा कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। नारायणायेति समर्पयामि। अथ मङ्गलम्। अथ मङ्गलम्। श्रियः कान्ताय श्रियः कान्ताय कल्याणनिधये कल्याणनिधये निधयेऽर्थिनां निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। श्रीनिवासाय मङ्गलम्। नमो आञ्जनेयं नमो दिव्यकायं नमो वायुपुत्रं नमो सूर्यमित्रम् नमो निखिलरक्षाकरं रुद्ररूपं नमो मारुतिं रामदूतं नमामि। नमो वानरेशं नमो दिव्यभासं नमो वज्रदेहं नमो ब्रह्मतेजम्।